ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमाहात्म्यम् अथ षष्ठोऽध्यायः। कुमारा ऊचुः अथ ते सम्प्रवक्ष्यामः सप्ताहश्रवणे विधिम् सहायैर्वसुभिश्चैव प्रायसाध्यो विधिस्मृतः। दैवज्ञम् तु समाहूय मुहूर्तं पृच्छ्य यत्नदः विवाहे यादृशं वित्तं तादृशं परिकल्पयेत्। नभस्य आश्विनोर्जौ च मार्गशीर्षशुचिर्नभाः एते मासा कथारम्भे श्रोतॄणां मोक्षसूचकाः। मासानां विप्रहेयानि तानि त्याजानि सर्वथा सहायाचेतरे तत्र कर्तव्यासोद्यमाश्च ये। देशे देशे तथा सेयं वार्ता प्रेष्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः। दूरे हरिकथा केचित् दूरे चाच्युतकीर्तनाः स्त्रियः शूद्रादयो ये च तेषां बोधो यदो भवेत्। देशे देशे विरक्ता ये वैष्णवा कीर्तनोत्सुकाः तेष्वेव पत्रं प्रेष्यं च तल्लेखनमितीरितम्। सदां समाजो भविता सप्तरात्रं सुदुर्लभः अपूर्वरसरूपैव कथा चात्र भविष्यति। श्रीभागवत पीयूष पानाय रसलम्बडाः भवन्तश्च तदा शीघ्रम् आयाद प्रेम तत्पराः। नावकाश कदाचिच्चेत् दिनमात्रं तदापि तु सर्वदा गमनं कार्यं क्षणोत्रैव सुदुर्लभः। एवमाकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेद्। तीर्थे वापि वने वापि गृहे वा श्रवणं मदं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलम्। शोधनं मार्जनं भूमेर्लेपनं धातुमण्डनं गृहोपसत्करमुद्धृत्य गृहकोणे निवेशयेद्। अर्वाक् पञ्चाकदो यत्नाद् आस्तीर्णानि प्रमेलयेद्। कर्तव्यो मण्टपप्रोचैः कदलीकण्ठमण्डितः फलपुष्पदलैर्विश्वङ्वित्तानेन विराजितः चतुर्दिक्षु ध्वजारोपो बहुसम्पद्विराजितः। ऊर्ध्वं सप्तैव लोकाश्च कल्पनीया सविस्तरं तेषु विप्राविरक्ताश्च स्थापनीया प्रबोध्य च। पूर्वं तेषामासनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तदा दिव्यम् आसनं परिकल्पयेत्। उदङ्मुखो भवेद्व्यक्त्वा श्रोता वै प्राङ्मुखस्तदा प्राङ्मुखश्चेद् भवेद्यक्त्वा श्रोत्वा चोदस्मुखस्तदा। अथवा पूर्वदिक्नेया पूज्य पूजकमध्यतः श्रोतॄणामागमे प्रोक्ता देशकालादिकोविदैः। विरक्तो वैष्णवो विप्रो वेदशास्त्रविशुद्धिकृत दृष्टान्तकुशलो धीरो वक्ता कार्योति निःस्पृहः। अनेकधर्मविभ्रान्ताः स्त्रैणापाखण्डवादिनः शुकशास्त्रकथोचारे त्याजास्ते यदि पण्डिताः। वक्तुपार्श्वे सहायार्थम् अन्यस्त्याभ्यस्तताविदः पण्डितः संशयच्चेता लोकबोधनतत्परः। वक्त्राक्षौर्यं प्रकर्तव्यं दिनादर्वाग्व्रताप्तये अरुणोदये सौ निर्वर्त्य शौचं स्नानं समाचरेत्। नित्यं संक्षेपदः कृत्वा सन्ध्याद्यं स्वं प्रयत्नदः कथा विघ्नविघाताय गणनाथं प्रपूजयेत्। पितॄन् सन्दर्प्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत्। मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्तदा कृष्णमुद्दिश्य मन्त्रेण चरेत् पूजा विधिं क्रमाद्। प्रदक्षिण नमस्कारान् पूजान्ते स्तुतिमाचरेत्। संसारसागरे मग्नं दीनं मां करुणानिधे कर्ममोहगृहीताङ्गं मामुद्धर भवार्णवात्।
श्रीमद्भागवतस्यापि तदपूजा प्रयत्नदः कर्तव्या विधिना प्रीत्या धूपदीपः समन्विता ततस्तु श्रीफलं धृत्वा नमस्कारं समाचारेत् स्तुति प्रसन्नचित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताख्योऽयं प्रत्यक्ष कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफल सर्वदा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव एवं दीनवज प्रोच्य वक्तारं चाध पूजयेत् सम्भूष्य वस्त्रभूषाभिः पूजान्देतं च संस्तवेद् शुकरूप प्रबोधज्ञ सर्वशास्त्र विशारद एतत् कथा प्रकाशेन मदज्ञानं विनाशय तदग्रे नियम पश्चात् कर्तव्य श्रेयसे मुदा सप्तरात्रं यथा शक्त्या धारणीय स एव हि वरणं पञ्च विप्राणां कथाभङ्ग निवृत्तये कर्तव्यं तैहरेर्जाप्यं द्वादशाक्षर विद्यया ब्राह्मणान् वैष्णवांश्चान् तदा कीर्तनकारिणः नत्वा सम्पूज्य दत्ताज्ञः स्वयमासनमाविशेद् लोकवित्तधनागार पुत्रचिन्तां व्युदस्य च कदाचित्तशुद्धमतिः स लभेत् फलमुत्तमम् आसूर्योदयमारभ्य सार्धत्रिप्रहरान्तकं वाजनीया कथा सम्यक् धीरकण्ठं सुधीमता कथा विराम कर्तव्यो मध्याह्ने कडिकाद्वयं तत् कदामनुकार्यं वै कीर्तनं वैष्णवैस्तदा मलमूत्रजयार्थं हि लघ्वाहारसुखावहः हविष्यानेन कर्तव्यो ह्येकवारं कथार्थिनाम् उपोष्य सप्तरात्रं वै शक्तिश्चेत् शृणुयात् तदा कृतपानं पयपानं कृत्वा वै शृणुयात् सुखम् फलाहारेण वा भाव्यम् एकभुक्तेन वा पुनः सुखसाध्यं भवेद्यत्तु कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कथा श्रवणकारकं नोपवासो वरप्रोक्तः कथा विघ्नकरो यदि सप्ताहव्रतिनां पुंसां नियमाचृणु नारद विष्णुदीक्षा विहीनानां नाधिकारः कथा श्रवे ब्रह्मचर्यमधः सुप्तिः पत्रावाल्यां च भोजनं कथा समाप्तौ भुक्तिं च कुर्या नित्यं कथाव्रती द्विदलं मधुतैलं च गरिष्ठान्नं तथैव च भावदुष्टं पर्युदिशितं जह्या नित्यं कथाव्रती कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरये च कथाव्रती वेदवैष्णव विप्राणां गुरुगोव्रतीनां तथा स्त्रीराजमहदां निन्दां वर्जयेद्य कथाव्रती रजस्वलान्त्यजम्लेच्च पतितव्रात्यकैस्तदां द्विजद्विड्वेदबाह्यैश्च न वदेद्य कथाव्रती सत्यं शौचं दया मौनम् आर्जवं विनयं तथा उदारमानसं तद् एवं कुर्यात् कथाव्रती दरिद्रश्च क्षयी रोगी निर्भाग्यः पापकर्मवान् अनपत्यो मोक्षकामः शृणुयात् च कथामिमाम् अपुष्पाका गवन्द्या च वन्द्याया च मृदार्भगा स्रवगर्भा च या नारी तया श्राव्या प्रयत्नदः एतेषु विधिना श्रावे तदक्षयतरं भवेत् अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा एवं कृत्वा व्रतविधिम् उद्यापनमधाचरेत् जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायोऽन्योद्यापनाग्रहः श्रवणेनैव पूतास्ते निष्कामा वैष्णवया ततः एवं नगाः यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च वक्तुश्च पूजाकार्यादिभक्तिदः प्रसाद तुलसीमाला श्रोतृभ्यश्चाधीयताम्
मृदङ्गताललितं कर्तव्यं कीर्तनं ततः जयशब्दं नमःशब्दं शङ्खशब्दं च करकारयेत् विप्रेभ्यो याजकेभ्यश्च वित्तमन्नं च दीयताम् विरक्तश्चेद् भवे प्राप्तो गीतावाच्या परेहनि गृहस्थश्चेतदा होमः कर्तव्यः कर्म शान्तये प्रतिश्लोकं तु जहुर्याद् विधिना दशमस्य च पायसं मधुसर्पिश्च तिलानादिकसंयुधम् अथवा हवनं कुर्याद् गायत्र्यासु समाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होमाशक्तौ बुधो हौम्यं दद्या तत्फलसिद्धये नानाछिद्रनिरोधार्थं न्यूनताधिगतानयोः दोषयो प्रशमार्थं च पडे नाम सहस्रकं तेन स्यास्तफलं सर्वं नास्त्यस्मादधिकं यतः द्वादश ब्राह्मणान् पाश्चात् भोजयेन्मधुपायसैः दद्यात् सुवर्णं धेनुं च व्रतः पूर्णत्वहेतवे शक्तौ फलत्रयमिदं स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरं सम्पूज्यावाहनाद्यैस्तद् उपचारैः सदक्षिणं वस्त्रभूषणगन्धाद्यैः पूजिताय यदात्मने आचार्याय सुधीर्दत्त्वा मुक्तः स्याद् भवबन्धनैः एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयः कुमारा ऊचुः इति ते कथितं सर्वं किं भूयः श्रोतुमिच्छसि श्रीमद्भागवतेनैव भुक्तिमुक्तिकरे स्थिते सूत उवाच इत्युक्त्वा ते महात्मानः प्रोचुर्भागवतीं कथां सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियदात्मनां यथाविधि ततो देवं तुष्टुवु पुरुषोत्तमं तदन्ते ज्ञानवैराग्य भक्तीनां पुष्टदा परा तारुण्यं परमं चाभूत् सर्वभूतमनोहरं नारदश्चकृतार्थोऽभूत् सिद्धे स्वीये मनोरथे पुलगीकृत सर्वाङ्गः परमानन्दसम्भृतः एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेमगद्गदया वाचा तानुवाच कृताञ्जलिः नारद उवाच धन्योऽस्म्यनुगृहीतोऽस्मि भवक्ति करुणापरैः अद्य मे भगवान् लब्धः सर्वपापकरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्येत बोधनः वैकुण्ठस्थो यदः कृष्णः श्रवणाद्यस्य लभ्यते सूत उवाच एवं ब्रुवति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् समायातः शुको योगेश्वरस्तदा तत्राययौ षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमाः कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्या परमोरु तेजसं सद्यः समुत्थाय दुदुर्महासनं प्रीत्या सुरर्षिस्तमपूजयत्सुखं स्थितो वदस्रं शृणुमालदां गिरम् श्रीशुक उवाच निगमकल्पपदरोर्गलितं फलं शुगमुगादामृतद्रवसंयुतं पिबद भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तववत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभुक्स्तदक्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वैषनामानां धनं यस्मिन् पारमहंस्यमेवममलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् प्रपठन् विचारणः परो भक्त्या विमुच्ये नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः
अदपि बन्धु सद्भाग्य मामुञ्जद कर्हिचित् सूत उवाच एवं ब्रुवाणे सदि बादरायणौ मध्ये सभायां हरिराविरासीत् प्रह्लाद बल्युद्धव फाल्गुणानिभिर्वृद सुरर्षिस्तमपूजयच्छदान् दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रिरे कीर्तनमग्रदस्तदा भवो भवान्या कमलासनस्तु तत्रागमत्कीर्तनदर्शनाय प्रह्लादस्तालधारि तरलगदितया चोदवकांस्यधारी वीणाधारी सुरर्षिस्वरकुशलतया रागकर्तार्जुनो न भूद् इन्द्रो वादी मृदङ्गं जय जय सुकरा कीर्तने ते कुमारा यत्राग्रे भावभक्ता सरसरजनया व्यासपुत्रो बभूव ननर्तमध्ये त्रिकमेव तत्र भक्त्यादिगानां नडवत्सु तेजसाम् अलौकिकं कीर्तनमेतदीक्ष्य हरिप्रसन्नोऽपि वजो ब्रवीतत् मत्तो वरं भावभृतात् वृण्णुध्वं प्रीतः कदा कीर्तनतोऽस्मि साम्प्रतम् श्रुत्वेति तद्वाक्यमधिप्रसन्नाः प्रेमाद्रचित्ता हरिमूचिरेते नगाः गाथासु च सर्वभक्तैः एभिस्त्वया भाव्यमिति प्रयत्नाद् मनोरथोऽयं परिपूर्णयीरत्तदेदि चोक्त्वान्दरदी तदो नमत्तच्चरणेषु नारद तदा शुकादीनपि तापसांश्च अधः प्रकृष्टा परिनष्टमोहाः सर्वे ययुपीदकदामृतास्ते भक्तिः सुधाभ्यां सकरक्षिता सा शास्त्रे स्वकीयेऽपि तदा शुकेन अधो हरिर्भागवतस्य सेवनात् चित्तं समायादि हि वैष्णवानाम् दारिद्र्यदुःखज्वरदाहितानां मायापिशाची परिमर्दितानां संसारसिन्धौ परिपादितानां क्षेमाय वै भागवतं प्रगर्जति शौनक उवाच शुकेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरर्षये कदा ब्रह्मैः छिन्दि मे संशयत्विमम् सूत उवाच आकृष्ण निर्गमातिंशत् द्वर्षाधिगकदले कलौ नवमीतो निभस्य च कदारम्भं शुकोऽकरोत् परीक्षिच्छ्रवणान्ते च कलौ वर्षशतद्वये शुद्धे शुचौ नवम्यां च धेनुजोर्कथयत्कथाम् तस्मादपि कलौ प्राप्ते त्रिंशद्वर्षगते सति ऊचूरुर्जे सीते पक्षे नवम्यां ब्रह्मणः सुताः इत्येतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नख कलौ भागवती वार्ता भगवन् रोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्येकहेतुमिक भक्तिविलासकारी सन्दक्तदानकमिदं पिबदादरेण लोके हि तीर्थपरिशीलन सेवया किम् स्वपुरुषमभिभीक्ष्य पाशहस्तं वदति यम किल तस्य कर्णमूले परिहर भगवत्कथासु मत्तान् प्रभुरहमन्यन् नृणां च वैष्णवानाम् असारे संसारे विषय विषसङ्गाकुलयदि यः क्षणार्धं क्षेमार्थं पिबद शुगगादातुलसुधां किमर्थं व्यर्थं भो व्रजद कुपते कुत्सिगतकदे परीक्षिक्षाची यच्छ्रवणगद मुक्त्युक्तिधदने रसप्रवाह संस्थेन श्रीशुके नेरिता कथा कण्ठे सम्बन्ध्यते येन स वैकुण्ठप्रभुरभवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य जगति शुककथादो निर्मलं नास्ति किञ्चित् पिब परमसुखे हेर्दोर्द्वादशास्कन्दस्तारम् एतां यो नियततया शृणोति भक्त्या यश्चैनां कथयति शुद्ध वैष्णवाग्रे तौ सम्यग्विद्धिकरणात् फलं लभेदे यथार्थ्यान हि भुवने किमप्यसाध्यम् इति श्रीमत्पद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये श्रवणविधिकथनं नाम षष्ठोऽध्यायः समाप्तमिदं श्रीमद्भागवतमाहात्म्यम् हरिः ओं तत्सत्
सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तुते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते।